जय कामेशी चामुंडे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षि त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जये जये जंभे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। भीमाक्षी भीषणदेवी सर्वभूतभयंकरी कराली विकराली च कामेश्वरी नमोऽस्तु ते। काली कराल विक्रांते कामेश्वरी हरप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूप प्रदीपे च नीलकूटनिवासिनी निशुंभशुंभमत्नी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। सर्वपापविनिर्मुक्तः परं निर्वाणमृच्छति श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्षः स्तुतिपातुनुत्सुके त्रयीमयि देवनुते नमामि। सीता सीते रक्तपिशाङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्य चिन्तये ज्योतिरूपिणी प्रणतोऽस्मि परां धीरां कामेश्वरी नमोऽस्तु ते। दंष्ट्राकरालवदने मुण्डमालोपशोभिते सर्वतः सर्वं देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपोलहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डे कुल्मालस्य तीक्ष्णदंष्ट्र महाबले शवयानास्थिते देवी कामेश्वरी नमोऽस्तु ते। इति श्रीकामाख्यादेवी स्तोत्रं सम्पूर्णम्।